शिवापसन्तु ओम गन्धाः सुगन्धाः पान्तु offer it to me offer the सुगन्धाः पान्तु ओम अक्षताः अक्षतञ्चारिष्टञ्चास्तु ओम सुमनसः सौमनस्यमस्तु ओम तत्त्वायामि ब्रह्मणा तन्तमानस्तदाशास्ते यजमानो हविद्भिः अहेडमानो वरुणेन बोध्युर्जगं समानायुक्तमोषीः अस्मिन् कलशे वरुणं ध्यायामि वरुणमावाहयामि आवाहितवरुणाय नमः तं पृथिव्यात्मने नमः गन्धं कल्पयामि खम् आकाशात्मने नमः पुष्पं कल्पयामि यं वायुवात्मने नमः धूपं कल्पयामि रं तेजोमयात्मने नमः दीपं कल्पयामि अमृतात्मने नमः वरुणाय नमः सकलाराधने स्वज्जितम् अस्तु ओम कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितः मूले तत्रस्थो ब्रह्मा मध्ये मातृगणः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरः ऋग्वेदः सामवेदो ह्यधर्मणः अङ्गैर्निषेधाः सर्वे कलशं तु समाश्रिताः अत्र गायत्री सावित्री शान्तिः पुण्यकृते तथा आयान्तु देव पूजार्थं कृतक्षयकारकाः सर्वे समुद्राः सरतस्तीर्थानि जलदानदाः गङ्गे जयने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु गङ्गाध्या सर्वतीर्थात्र सन्निहिताः सन्तु ओम यत्पुण्यं नक्षत्रं तद्वेदोपव्युषं यदा वै सूर्य उदेते अथ नक्षत्रं नैते यावति तत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावति कुर्वेते कार्ये स्यात् पुण्याय कुरुते मह्यं सकुटुम्बिने महाजना नमस्कुर्वाणाय श्रीवचनमपेक्षमाणाय अद्य क्रीष्यमाण सीता विवाह कर्मणः पुण्याहं भवन्तो ब्रवन्तो ओम पुण्याहं भवन्तो ब्रवन्तो पुण्याहं भवतो ब्रह्मतो ओम पुण्याहं ओम स्वस्ति न इंद्रो वृत्रश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु अन्यं सह कुटुम्बिने महाजना नमस्कुर्वाणाय आशीर्वचनमपेक्षमाणाय अद्य करिष्यमाण सीता विवाह कर्मणे स्वस्ति भवन्तो आयुष्मते स्वस्ति स्वस्ति भवन्तो ब्रुवन्तो आयुष्मते स्वस्ति स्वस्ति भवन्तो ब्रुवन्तो आयुष्मते स्वस्ति मुद्यास्माभ्येर्मनो सत्या मित्रं देवं मित्रदेजन्नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतरुजीवेम शतरस्सवीराः मह्यं सकुटुम्बिने महाजना नमस्कुर्वाणाय शीर्वचनमपेक्षमाणाय अद्य करिष्यमाण सीता विवाह कर्मणः ऋद्धिं भवन्तो ब्रुवन्तो कर्मरथ्यतां वृद्धिं भवन्तो वृद्धिं भवन्तो ब्रुवन्तो मह्यं सकुटुम्बिने महाजना नमस्कुर्वाणाय शीर्वचनमपेक्षमाणाय अद्य करिष्यमाण सीता विवाह कर्मणः कल्याणं भवन्तो ब्रुवन्तो अस्तु कल्याणं भवन्तो ब्रुवन्तो अस्तु कल्याणं भवन्तो ब्रुवन्तो अस्तु कल्याणं मह्यं सकुटुम्बिने महाजना नमस्कुर्वाणाय शीर्वचनमपेक्षमाणाय अद्य करिष्यमाण सीता विवाह कर्मणः शरीरस्मृति भवन्तो ब्रुवन्तो अस्तु श्रीरस्मृति भवन्तो ब्रुवन्तो अस्तु श्रीरस्मृति भवन्तो ब्रुवन्तो अस्तु श्रीः शुक्राङ्गारकपदबृहस्पतिशनेश्वरः केतुसोमसहितादित्यप्रोगा सर्वे ग्रहाः प्रीयन्तां व्यापकदेवता सपरिवार श्रीरामचन्द्रस्वामी प्रीयन्तां शान्तिः पुष्टिस्पुष्टिश्चास्तु अनेन स्वस्ति पुण्याः वाचनकर्मणः श्री परमेश्वरः प्रीयन्ताम् ओम हिरण्यवर्णाश्चयः पावकाय सुजातः कश्यपो यास्मिन्द्रः अग्निज्ञागर्भन्दतिरे विरूपास्ताना पश्यग्रस्यो न भवन्तो या साकुन्द्राजा वरुणो जातिमध्ये सत्यानृते अपश्यञ्जनानां मधुश्रुतश्रुतयो याः पावकास्ताना पश्यग्रस्यो न भवन्तो यां देवादिविकृण्वन्ति भक्षण्यान्तरिक्षे बहुधा भवन्ति यां पृथिवीं वयसोत्तन्ति शुक्रास्ताना पश्यग्रस्यो न भवन्तो शान्तिः पुष्टिस्तुष्टिष्ठास्तु
स्वस्ति पूर्वोच्चरित एवं गुणविशेषेण विशिष्टायां पुण्यायां पुण्यकाले महापुण्याय शुभतिथौ मम उपात्तान् समस्तान् दुरितान् क्षयद्वारान् श्री परमेश्वरान् प्रीत्यर्थं श्री सीताराम चंद्रयोः कल्याण उत्सवं कर्तुं नांदे मातृका पूजनं करिष्ये. Now we are doing Nandi Matrika Pujanam. We are to start the Sitarama Kalyanam. We are praying the ancestors of the Yajamana to get the eligibility to perform the Sitarama Kalyanam. आवाहयामि ओम पद्मायै नमः ओम भूर्भुवस्वरं आवाहयामि ओम भूर्भुवस्वरं शच्ये नमः आवाहयामि ओम भूर्भुवस्वरं मेधायै नमः आवाहयामि ओम भूर्भुवस्वरं सावित्र्यै नमः आवाहयामि ओम भूर्भुवस्वरं विजयायै नमः आवाहयामि ओम भूर्भुवस्वरं जयायै नमः आवाहयामि ओम भूर्भुवस्वरं देवसेनायै नमः आवाहयामि ओम भूर्भुवस्वरं सुधायै नमः आवाहयामि ओम भूर्भुवस्वरं स्वाहायै नमः आवाहयामि ओम भूर्भुवस्वरं मातृभ्यो नमः आवाहयामि ओम भूर्भुवस्वरं लोकमातृभ्यो नमः आवाहयामि ओम भूर्भुवस्वरं